वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। सर्वेभ्यो नमो नमः। अद्य छन्दशिक्षणवर्गस्य समारोपकार्यक्रमः वर्तते। अस्मिन् कार्यक्रमे मुख्यातिथिरूपेण समागताः सन्ति डॉक्टर मणिशर्मा महोदयः, तथैव उपाध्यक्षरूपेण अस्ति अस्माकं एकलव्यपरिसरस्य निर्देशकमहोदयः, तथा च दक्षिण आसाम प्रान्तस्य संस्कृतभारत्याः उपाध्यक्षः प्रोफेसर् प्रभातकुमार महापात्रवर्यः। अपि च अयं वर्गः ये सञ्चालितः सः अस्माकं शिक्षकमहोदयः डॉक्टर जितेन्द्र तिवारी वर्यः। एतेषां सर्वेषाम् अहं कार्यक्रमे अस्मिन् स्वागतं करोमि। कार्यक्रमस्य आरम्भः मङ्गलाचरणेन भवति, अतः प्रियांका भगिनीम् अहम् आह्वयामि मङ्गलाचरणं करोतु इति। धन्यवादः। सर्वेभ्यो नमो नमः। बालार्काभतनुं द्विपेन्द्रवदनं विघ्नेशपञ्चाननं गुञ्जाक्षाट्पदपुञ्जमेदुरवदा श्रीमत्कटोद्भासितं राजप्यालविभूषणं सुरतरुं भक्तार्थदाने सदा वन्दे तं हिमवत्सुताङ्गजनुषम् देवं गणेशं मुहुः देवं गणेशं मुहुः देवं गणेशं मुहुः। धन्यवादः। धन्यवाद भगिनी। अधुना ध्येयमन्त्रं कथयितुम् अनामिका भगिनीं सूचयामि। अनामिका भगिनी। अस्तु, अनामिका भगिनी तो नास्ति, तर्हि धनंजय महोदय भवान् ध्येयमन्त्रं कथयतु। नमस्कारः। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम्। संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन्, संस्कृतस्य कृते यजन्, आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। वन्दे संस्कृतमातरम्। धन्यवादः। अधुना अस्मिन् कार्यक्रमे अस्माकम् अतिथेः सन्ति, तेषां परिचयं कारयितुं विक्रम विश्वास महोदयम् अहम् आह्वयामि।
विक्रम विश्वास महोदयः अत्र अस्ति। नमस्कार नमस्कार नमः सर्वेभ्यः। वयं सर्वेपि अस्माकं छन्दशिक्षणवर्गस्य समारोपकार्यक्रमे वयं सर्वेपि उपस्थिताः स्मः। दशदिनात्मकः अयं वर्गः इति आसीत्। अद्य तस्यैव वर्गस्य समारोपः इति वर्तते। अस्मिन् समारोपकार्यक्रमे मुख्य अतिथिरूपेण मुख्यवक्ता अपि अस्ति। अहं महोदयस्य परिचयं कारयामि। आदरणीयः डॉक्टर मणि शर्मा महोदयः व्यक्तिगतजीवने शरैघाट इति महाविद्यालयस्य अध्यक्षः इति अस्ति। अपि च बहुभ्यः वर्षेभ्यः संस्कृतभारत्याः कार्यकर्तारूपेण कार्यं कुर्वन् अस्ति। विविधानि उत्तरदायित्वानि निर्वहन् सम्प्रति महोदयः संस्कृतभारत्याः उत्तर आसाम इति प्रान्तस्य गुवाहाटी महानगरस्य अध्यक्षरूपेण सम्प्रति महोदयस्य उत्तरदायित्वम् इति अस्ति। अस्मिन् कार्यक्रमे अस्माकं प्रान्ते च महोदयं हार्दं स्वागतं कुर्मः। अपि च अस्मिन् कार्यक्रमे अध्यक्षरूपेण उपस्थितः अस्ति प्रोफेसर प्रभात कुमार महापात्र महोदयः। एषः महोदयः केन्द्रीय संस्कृत विश्वविद्यालयस्य एकलव्य परिसरस्य निदेशकरूपेण महोदयस्य कार्यम् अस्ति। संस्कृत भारती इति संगठनस्य दक्षिण असम इति प्रान्तस्य प्रान्त उपाध्यक्षरूपेण महोदयस्य उत्तरदायित्वम् इति अस्ति। महोदयमपि अस्मिन् कार्यक्रमे वयं स्वागतं व्याहरामः। अन्ये उपस्थितः अस्माकं प्रान्तस्य प्रान्तमन्त्री महोदयः आदरणीयः गौतम चक्रवर्ती महोदयः, प्रान्त सहमन्त्री महोदयः अपूर्व शर्मा महोदयः, प्रान्तस्य सह प्रशिक्षण प्रमुखा डॉक्टर मंजुषा चेन्ने महोदया, प्रान्तस्य पत्रचार प्रमुखा डॉक्टर तपनशील महोदयः। अस्माकम् अस्मिन् वर्गे प्रशिक्षकरूपेण उपस्थितः आसीत्, यः प्रशिक्षकरूपेण अस्माकं कृते प्रशिक्षणं दत्तवान् आदरणीयः डॉक्टर जितेन्द्र तिवारी महोदयः। त्रिपुरा विभागस्य विभागसह संयोजकः डॉक्टर श्रीकर महोदयः। एतान् सर्वान् अपि अहं हार्दं स्वागतं करोमि अस्मिन् कार्यक्रमे। अन्ये अस्माकं संस्कृतभारत्याः अन्ये च कार्यकर्तारः, अपि च अस्मिन् कार्यक्रमे ये मूलाः अर्थात् शिक्षार्थिनः प्रतिदिनं निरन्तरं ते कक्षायाम् अस्मिन् वर्गे उपस्थिताः आसन्, तान् सर्वान् अपि अहम् एकतन्त्रेण हार्दं स्वागतं करोमि। अन्ये सञ्चालिका महोदया पूर्णिमा देवनाथ महोदयमपि स्वागतं करोमि। धन्यवादः, नमस्कारः। धन्यवाद विक्रम महोदय। अधुना कार्यक्रमे अस्मिन् एकं गीतं श्रावयितुं हरिप्रसन्न अधिकारी ताम् आकारयामि। सर्वेभ्यो नमो नमः। अहम् एकं गीतं गायामि। अवनितलं पुनरवतिर्लास्यात्, अवनितलं पुनरवतिर्लास्यात् संस्कृतगङ्गाधारा,
धीरवगीरथवंशोऽस्माकं धीरवगीरथवंशोऽस्माकं वयं तु कृतनिर्धारा वयं तु कृतनिर्धारा निपततु पण्डितहरशिरसि प्रवहतु नित्यमिदं वचसि प्रवहतु वैयाकरणमुखं पुनरपि वहताच्चन मनसि पुत्रसहस्रं समुद्धृतं स्यात् पुत्रसहस्रं समुद्धृतं स्यात् यान्तु च जन्म विकारा धीरवगीरथवंशोऽस्माकं धीरवगीरथवंशोऽस्माकं वयं तु कृतनिर्धारा वयं तु कृतनिर्धारा ग्रामं ग्रामं गच्छामः संस्कृतशिक्षां यच्छामः सर्वेषामपि तृप्तिहितार्थं सक्लेशं न हि गणयेम दिते प्रयत्ने किं न लभेत दिते प्रयत्ने किं न लभेत एवं सन्ति विचारा धीरवगीरथवंशोऽस्माकं धीरवगीरथवंशोऽस्माकं वयं तु कृतनिर्धारा वयं तु कृतनिर्धारा या माता संस्कृतिमूला यस्या व्याप्तिः सुविशाला वाङ्मयरूपा सा भवतु लसतु चिरं सा वाङ्माला दूरवाणीं जनवाणीं कर्तुं दूरवाणीं जनवाणीं कर्तुं यतामहे कृतिशूरा धीरवगीरथवंशोऽस्माकं धीरवगीरथवंशोऽस्माकं वयं तु कृतनिर्धारा वयं तु कृतनिर्धारा वयं तु कृतनिर्धारा वयं तु कृतनिर्धारा। धन्यवादः। धन्यवाद भ्राता। अधुना कार्यक्रमस्य प्रतिवेदनं करिष्यति डॉक्टर मंजुषा चेन्नै थेम्दो महोदयाः। तामहम् आकारयामि, कृपया प्रतिवेदनं करोतु इति। ध्वनिः श्रूयते? आं श्रूयते। वीणापाणिविभूषितां विद्यावैभवदायिनीं वन्दे विश्वविमोहिनीं परावाणीं च शारदाम्। सभायै नमः। अद्य छन्दश्शिक्षणवर्गः अस्य समारोपकार्यक्रमः वर्तते। अत्र आभासीयमाध्यमेन समुपस्थितेभ्यः समेभ्यः मे प्रणतिततिं समर्पयामि। संस्कृत भारती दक्षिण असम प्रांत पक्षतः संस्कृत मासम् उपलक्ष्य संपूर्ण मास यावत् एवं वर्गाः प्रचालनीयाः इति अस्माभिः निर्णीतम्। तदनु अयं द्वितीयः छन्दश्शिक्षणवर्गः अस्य मासस्य 10 दिनाङ्कतः अद्य यावत् अर्थात् 17 दिनाङ्क यावत् प्राचलत्। इतः पूर्वम् अपि मन्त्रोच्चारणवर्गः अत्र अभवत्, यत्र च अस्मिन् वर्गे 20 छन्दसां लयबद्धशिक्षणं छात्रेभ्यः प्रदत्तम्। अस्मिन् वर्गे प्रायः 50 प्रतिभागिनः प्रतिदिनं समुपस्थाय लाभान्विताः सञ्जाताः। पञ्जीकरणं तु सपाद 100 जनाः अकुर्वन्, परन्तु तेषु 50 एव अत्र उपस्थिताः आसन्। 10 दिनाङ्के जाते उद्घाटन कार्यक्रमे मुख्यातिथिरूपेण समागताः आसन् संस्कृत भारत्याः ईशान्य क्षेत्रस्य क्षेत्र संयोजकाः मान्याः डॉक्टर रंजीत कुमार तिवारी वर्याः। ये च सम्प्रति कुमार भास्कर वर्मा संस्कृत पुरातन अध्ययन विश्वविद्यालये परीक्षा नियन्त्रक कार्यं समुद्वहन्ति। तथैव सारस्वताधिति पदं भूषितम् आसीत् तस्मिन् दिने डॉक्टर विश्वबन्धु महोदयैः।
ये च त्रिपुरा विश्वविद्यालयस्य संस्कृतविभागे सहप्राध्यापकत्वेन कार्यरताः सन्ति। तथैव अद्य समारोपकार्यक्रमे मुख्यातिथित्वेन विराजन्ते डॉक्टर मणिशर्मा वर्यः। तेषां मार्गदर्शनम् अस्माभिः प्राप्यते। अस्मिन्नेव आभासीय मञ्चे अध्यक्षीय उद्बोधनाय समुपस्थिताः सन्ति संस्कृत भारती दक्षिण आसाम प्रान्तस्य उपाध्यक्षाः तथा च केन्द्रीय संस्कृत विश्वविद्यालयस्य एकलव्य परिसरस्य निदेशकाः मान्याः आचार्याः प्रभात कुमार महापात्र वर्याः। अमीषां मार्गदर्शनेन अद्य वयं सर्वे कृतकृत्याः भवामः। अन्यच्च यस्य उपस्थितिं विना अस्य वर्गस्य सञ्चालनमेव शक्यं नासीत् स च वर्तते छन्दश्शिक्षण वर्गस्य सञ्चालकः वर्गशिक्षकः मार्गदर्शकश्च समादरणीयः साहित्यशास्त्रे कृतभूरि परिश्रमः डॉक्टर जितेन्द्र तिवारी महोदयः। महोदयस्य आकर्षक अध्यापनेन सर्वे प्रतिभागिनः उपकृताः समभवन्। अतः संस्कृत भारती दक्षिण आसाम प्रान्तान्तर्गत त्रिपुरा विभाग पक्षतः भूयो भूयो धन्यवादाः। इतः परमपि एवमेव अस्माकं साहाय्यं करिष्यन्ति एते महाभागाः इति आशासे। इदं यत् छन्दश्शास्त्रं वर्तते तत् कुतः कथम् आगतं भवन्तः कथं पठितवन्तः तस्मिन् विषये एकं श्लोकम् अत्र वक्तुम् इच्छामि। छन्दो ज्ञानमिदं भवान् भगवतो लेभे सुराणां पतिस् तस्माद् दुश्चवनस्ततः सुरगुरुर्माण्डव्यनामा ततः माण्डव्यादपि सैतवस्ततः ऋषिर्यास्तस्ततः पिङ्गलस्तस्येदं यशसा गुरोर्भुवि धृतं प्राप्यास्मदाद्यैः कृतम्। एवं परंपरा द्वारा छन्दश्शास्त्रम् अग्रे गतं तद् भवद्भिः अस्मिन् छन्दश्शिक्षण वर्गे अस्माकं ये सञ्चालक शिक्षकाः आसन् डॉक्टर जितेन्द्र तिवारी महोदयाः ते भवतां कृते संक्रमितवन्तः। अतः अहं पुनरेकवारं तेभ्यः धन्यवादं वितनोमि। इत्थं वर्गस्यास्य प्रतिवेदन कार्यं सम्पाद्य विरमामि विस्तरात्। जयतु संस्कृतं जयतु भारतम्। धन्यवादः। धन्यवाद महोदय। अधुना अस्मिन् वर्गे ये केऽपि अनुभवप्राप्ताः सन्ति स्व अनुभव कथयितुम् अहम् अत्र प्रिया चक्रवर्ती भगिनीम् आह्वयामि। नमस्कारः, शुभ सन्ध्या। संस्कृत सप्ताहः परिपालनस्य अद्य द्वितीयदिनं। बहुविधैः कार्यक्रमैः आविश्वे सर्वत्र परिपाल्यते संस्कृत सप्ताहः। अहमस्मि रिया चक्रवर्ती। भवतां भवतीनां च समक्षं छन्दश्शिक्षणवर्गस्य अनुभवविषये कथयामि। तत्पूर्वं मम गुरुभ्यः शिक्षकेभ्यः तथा च अत्र उपस्थितेभ्यः सर्वेभ्यः संस्कृतप्रेमिभ्यः सुरभारती समुपासकेभ्यः सारस्वत साधकेभ्यः अग्रजेभ्यः अग्रजाभ्यः च श्रद्धापूर्वकं प्रणामं ज्ञापयामि। उतः मम अनुभवकथने यदि कुत्रापि त्रुटिः भवति चेत् कृपया तत् स्वस्याः क्षमासुन्दरदृष्ट्याः मार्जनाय अनुरुन्धेयम्। इदानीं परं पुरुषं स्मृत्वा प्रारम्भं करोमि। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपात्वमहं वन्दे परमानन्दमाधवम्। संस्कृत भारत्याः दक्षिण आसाम प्रान्तेन समायोजिते अस्मिन् अभिरूपभूयिष्ठ ज्ञानयज्ञ स्वरूपे अष्टदिवसीय छन्दश्शिक्षणवर्गे मान्यवरः जितेन्द्र महोदयस्य छात्राणि कृत्वा हृदि मे अतीव आनन्दः जातः। आचार्य अतीव सुन्दररूपेण छन्दसां लयादि विषयान् अस्माकं पुरतः प्रस्तुतवान्। अस्मिन् वर्गात् बहु किमपि ज्ञातवती यत्
पूर्वे न कदापि पठितं श्रुतं च, यथा चण्डीशतकम् इत्यादीनि। सदा ईशान्मुखेन महोदयः अस्मान् पाठितवान्। क्षम्यतां, सदा हसन्मुखेन महोदयः अस्मान् पाठितवान्। अधुना छन्दशिक्षणवर्गस्य समापनकार्यक्रमः चलति, परन्तु मनः इच्छति इतोपि सत्रं कर्तुं। भूयांसि धन्यवादाः जितेन्द्रमहोदयान् प्रति, तथा च संस्कृतभारत्याः दक्षिणः आसामप्रान्तं प्रति अस्य छन्दशिक्षणवर्गस्य आयोजनार्थं नमो नमः। धन्यवाद भगिनी। पुनः स्व अनुभवं कथयितुं दीपन्नाथ ताम् आह्वयामि। सर्वेभ्यः नमो नमः। समारोप कार्यक्रमे उपस्थिताः एकलव्य परिसरस्य प्रोफेसर प्रभात कुमार महापात्र महोदयः एवं च अस्माकं शिक्षकः जितेन्द्र महोदयः, सर्वेभ्यः मम प्रणामः। तथा च अस्माकं संस्कृतभारत्याः प्रान्तमन्त्री गौतम महोदयः, सर्वेभ्यः मम नमस्कारः। अहं मम अनुभवः वदामि। छन्द विषयं बहु सम्यक् वर्गः आसीत्। अहं प्रथमवारम् एतादृशं वर्गे अंशग्रहणं कृतवान्। छन्दविषये किमपि ज्ञानं न आसीत्। तत्र महोदयः सम्यक्तया पाठितवान्, बहु किमपि ज्ञानं प्राप्तवान्। मम इच्छा अपि अस्ति एतादृशं वर्गः इतोपि अग्रे भवेत्, तथा वयम् इतोपि ज्ञानं प्राप्स्यामः। तथा च यत् स्तोत्रं पाठितवान्, तस्य अपि प्रायः 21 छन्दः महोदयः पाठितवान्। एतादृशं यदि इतोपि चर्चा भवति, महोदयः अभ्यासं कारयति, वर्गं चालयन्ति, तर्हि वयम् इतोपि ज्ञानं प्राप्स्यामः। वस्तुतः वर्गः बहु सम्यक् एव आसीत्। बहु सम्यक्तया महोदयः भग्नं कृत्वा एकमेकम् अक्षरं महोदयः सम्यक्तया कथं द्विगुरुः कथं लघु भवति सर्वं विषये सम्यक्तया बोधितवान्, पाठितवान्। बहु आनन्दं प्राप्तवान्। मम एकमेव इच्छा अस्ति, अग्रे इतोपि एतादृशं वर्गः भवेत्। अहं प्रार्थयामि आचार्याणां कृते। एतदेव मम अनुभवः अस्ति। सर्वेभ्यः पुनः नमस्कारः अस्ति। अत्र एव मम लघु अनुभवः कथनम् अहं समापयामि। नमो नमः। तथा च संस्कृतसप्ताहस्य शुभकामनां ज्ञापयामि सर्वेभ्यः। धन्यवादः। इतोपि स्व अनुभवं वक्तुम् इच्छति चेत् वक्तुं शक्नोति। कोऽपि एकः अथवा द्वयम् अस्ति वा? अस्ति कोऽपि अनुभवं वक्तुम् इच्छति? अस्तु, तर्हि अधुना अस्मिन् वर्गस्य यः वर्गशिक्षकः वर्तते सः अस्माकं किञ्चित् मार्गदर्शनं कारयति। तामहम् अनुरोधं करोमि, कृपया अस्माकं मार्गदर्शनं करोतु इति। सर्वेभ्यः संस्कृतसमुपासकेभ्यः नमस्काराः। नीलाम्बुजश्यामलकोमलाङ्गं सीतासमारोपितवामभागं माणौ महासायकचारुचापं नमामि रामं रघुवंशनाथम्।
अत्र सर्वेभ्यः अत्र ये सर्वे समुपस्थिताः सन्ति तेभ्यः सर्वेभ्यः स्वागतं। तान् सर्वान् प्रणम्य भवतः सर्वान् प्रणम्य किञ्चित् नाम इतः परं सर्वं निवेदितमेव। इदानीं किं मार्गदर्शनं करोमि। वस्तुतः ये प्रतिभागिनः आसन्, जिज्ञासवः आसन्, सम्यक्तया अत्र अधीतवन्तः, इतोपि यदि अभ्यासं करिष्यन्ति, वस्तुतः प्रयोगः अत्र अभ्यासः एव कारणम्। अहं निष्कर्षसन्दर्भे तथा च सारांशे अहम् उक्तवान् आसं यः एव यावदाधिक्येन अभ्यासं करिष्यन्ति, प्रयोगं करिष्यन्ति, तर्हि यथाशीघ्रं छन्दोज्ञानम् इतोपि आधिक्येन भविष्यति। पुनः छन्दोज्ञानं वस्तुतः अनिवार्यमेव। ये केऽपि सन्ति पद्यज्ञानं विना, छन्दोज्ञानं विना वस्तुतः सर्वं वाङ्मयं छन्दोयुक्तं वर्तते। तत्र भेदाः सन्ति, काव्यभेदाः सन्ति, गद्यं पद्यम् इति उभयं। तर्हि नाम यदि गद्यमस्ति चेत् पद्यमपि अस्ति। तर्हि यदि पद्यस्य ज्ञानं करणीयं चेत् छन्दोज्ञानम् अनिवार्यमेव। तेन विना गतिः एव नास्ति। अत एव छन्दोज्ञानं कथं भवेत्? अधीत्य नाम सम्यक्तया यदि अधीयते, पठनं करिष्यते, तदा एव तस्य ज्ञानं भविष्यति। अत्र ये जिज्ञासवः आसन् तथा च शिक्षार्थिनः आसन्, ते सर्वे सम्यक्तया पठितवन्तः। भवद्भिः श्रुतं, सर्वैः श्रुतमपि अनुभवकथनं कृतवन्तः। इतः पुनः अहं मह्यम् अवसरम् अत्र पाठयितुं दत्तम्। अत एव अहं सादरं कृतज्ञतां निवेदयामि। संस्कृतभारती दक्षिण असम प्रान्तस्य अयं प्रकल्पः बहु उत्तमः वर्तते। अत्र ये छात्राः सन्ति तथा च जिज्ञासवः सन्ति, प्रतिभागिनः सन्ति, इतोपि पद्योच्चारणं करिष्यन्ति। अनुष्टुप् छन्दः आरभ्य वयं किं सरद्धरापर्यन्तम्, आर्यापर्यन्तं, नाम आर्या तु प्रथममेव अध्येतव्यं। परञ्च यदि किम् आर्यां प्रथममेव पठिष्यन्ति चेत् किमपि नावगमिष्यन्ति। वस्तुतः किञ्चित् कठिनमस्ति। इतोपि आर्याविषये पृथक्तया चर्चां वयं यदि समयः मिलति चेत् कुर्मः। वस्तुतः आर्याछन्दः कठिनं वर्तते। परञ्च यानि छन्दांसि वयम् अत्र अधीतवन्तः, तानि प्रायः सर्वाणि किं कठिनानि तु सन्ति। परञ्च यदि सम्यक्तया प्रयोगः क्रियते, अभ्यासः क्रियते चेत् इतोपि तेषाम् अभ्यासः भविष्यति इति निश्चितम्। अहं विभावे पुनः सम्यक्तया अभ्यासं करिष्यन्ति। यदि समयः मिलति चेत् पुनः वयम् अनेन माध्यमेन, नो चेत् प्रत्यक्षरूपेण यत्र कुत्रापि वर्गः भवति चेत् दिनत्रयात्मकं, पञ्चदिनात्मकं वा। वस्तुतः अत्र तु एकघण्टात्मके काले वयं सप्तदिनेषु एतावत्पर्यन्तम् अधीतवन्तः। यदि दिनत्रयात्मकम् आफ्लैन् भवति चेत् आदिनं यदि नाम पठामः चेत् इतोपि सम्यक्तया अधीतुं शक्नुमः। तथा च आफ्लैन् इत्यस्य अधिकं माहात्म्यं भवति। सम्मुखे यदा छात्राः पठन्ति चेत् इतोपि किं सम्यक्तया अभ्यासः भवति। चेत् यदि एवं प्रकल्पः भवति चेत् कदाचित् सम्यक् भविष्यति। अत्र अस्माकं निदेशकाः अपि सन्ति। तादृशः प्रकल्पः अस्माकं परिसरे अपि करणीयः अहं चिन्तयामि। अहं यदि परिसरे अपि एवं प्रकल्पः भविष्यति, अन्ये प्रतिभागिनः अपि आगमिष्यन्ति चेत् इतोपि सम्यक् भविष्यति इत्युक्त्वा एव अहं विरमामि। मह्यम् अवसरं दत्तम्, अत एव पुनः अहं कृतज्ञतां निवेदयामि। सर्वान्
नमामि। धन्यवादः। धन्यवाद महोदय। अस्मिन् छन्दशिक्षणमार्गे इतोपि अग्रे गमनार्थं महोदयः मार्गदर्शनं दत्तवन्तः, अतः पुनः धन्यवाद महोदय। अधुना अस्मिन् वर्गे श्लोकगानं कर्तुं पुनः हरिप्रसन्न भ्राताम् अहम् आह्वयामि। नमो नमः। अहं श्लोकं गायामि। व्यालं वालं मृणालतन्तुभिरसौ रोधुं समुद्रिम्भते चेत्तुं वज्रमणिं शिरिषकुसुमा प्रान्तेन संयते माधुर्यं मधुबिन्दुना रचयितुं क्षाराम्बुधेरिहते नेतुं वाञ्छति यः खलान् पथि सता सूक्तैः सुधाय सन्धिभिः सूक्तैः सुधाय सन्धिभिः। धन्यवादः। धन्यवादः। अधुना मुख्यातिथिभाषणं भवति। अहं मुख्यातिथिमहोदयं डॉक्टर मणिशर्मा महोदयं निवेदयामि यत् स्वभाषणेन अस्माकम् उद्बोधयतु इति। सर्वेभ्यो सर्वाभ्यस्य नमो नमः। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। चतुर्मुखमुखाम्भोज वनहंसवधूर्मम मानसे रमतां नित्यं सर्वशुक्ला सरस्वती। हरि ओम्। सर्वेभ्यो सर्वाभ्यश्च नमो नमः। अत्र अस्मिन् अन्तर्जालीय माध्यमेन विराजमाना अध्यक्षपादः एकलव्य परिसरस्य निर्देशक महोदय प्रोफेसर प्रभा महोदय, प्रशिक्षक रूपेण विराजमाना डॉक्टर जितेन्द्र तिवारी महोदय, यः खलु माम् आहूतवन्तः सूचितवन्तः अद्य समापन समारोहस्य विषये प्रान्तमन्त्री गौतम चक्रवर्ती महोदय, अत्र ये खलु विराजमानः संसालिका अस्ति पूर्णिमा, मंगलाचरणं पाठयति प्रियंका भगिनी, धनंजय ध्येयमन्त्रं पाठयति हरिप्रसन्न महोदय, प्रथमतः गीतं यत् गायति तस्य यदि सारमर्मं यदि सर्वे यदि अनुभवं कर्तुं शक्यते तर्हि किं करणीयं, केन प्रकारेण अग्रेसरणीयम् इति विषयं स्पष्टं भविष्यति। अत्र अस्माकं अद्य मम कृते सौभाग्यस्य विषयः यत् भवतां सर्वेषां समक्षे किञ्चित् वक्तव्यं स्थापयितुम् आहूतवन्तः। तन्निमित्तं गौतम चक्रवर्ती महोदयम् अहं धन्यवादं ददामि। कारणम् एवं प्रकारेण एव परिचयः भवति सर्वेषां संस्कृतानुरागिणां, संस्कृतप्रेमिणां, संस्कृतजीविनां सह। अहमस्मि गुवाहाट्यां, भवन्तः तत्र एकलव्य परिसरे, तत्र अग्रे मंजूषा भगिनी सूचितमासीत् यत् वेदपाठस्यापि आयोजनमासीत्। इदानीं छन्दपाठ विषये जितेन्द्र तिवारी महोदय अतीव सुन्दरतया उपस्थापितमिति सर्वे अनुभवकथने तत्र सूचितमस्ति। छन्दः तु अतीव सुन्दर विषय अस्ति। छन्दसः यदि ज्ञानं न भवति
तर्हि श्लोकस्यापि अर्थम् अवगन्तुं न शक्यते। प्रथमतः छन्दविषये यदि किमपि पाठनीयं भवति तत्र छन्द किम् अस्ति, कति विधाः वर्तन्ते तद्विषये किमपि ज्ञातव्यं भवति। तत्र छन्दः समवित्त, अर्धसम, विषमवित्त इति त्रिभागं वर्तते। तत्र समवित्त, अर्धसमवित्त, विषमवित्त। पद्यं भवति तत्र किं चतुष्पदी, पद्यं चतुष्पदी, तत्स वृत्तं जातिरिति द्विधा इति छन्दमञ्जरी इति ग्रन्थे उल्लेखं वर्तते। वृत्तम् अक्षरसङ्ख्यात्तं जाति मात्रा कृता भवेत्। मात्रा इत्युक्ते तत्र ह्रस्व दीर्घ इति विषये यदि ध्यानं दद्मः तदा पाठमपि सरलं भवति, सुन्दरं भवति, सुललितं च भवति। अतएव तत्र छन्द अध्ययन विषये सर्वदा ह्रस्व दीर्घ इति विषये यदि ध्यानं ददाति सुन्दरं भवति। छन्द प्रत्येकस्य छन्दसः सुरः भिन्नः भवति। वयं यदा तत्र लघु आसम्, अतीव लघु आसम्, पंचम षष्ठ वा सप्तम कक्षायाम् अष्टम एवं आसम्, तदा तत्र रेडियो मध्ये अस्माकं गुरुपादः मुकुन्दमाधव शर्मा महोदय तत्र संस्कृत पाठनस्य प्रारम्भं कृतासीत्। तस्मिन् समये प्रथमतः श्लोकमेकं तत्र श्रावयति स्म। यदि गायामः केयूरान् विभूषयन्ति पुरुषं हारा न चन्द्रोज्ज्वला न स्नानं न विलोपनं न कुसुमं नालङ्कृता मूर्धजा, एवं प्रकारेण यदि गायामः तदा सुन्दरं न भवति, सुललितं च न भवति। श्रुतं वा मम स्वरः? हरि ओम्। आम्। अस्तु। किन्तु तत्र रेडियो इति यन्त्रे यदा प्रातःकाले संस्कृतस्य पाठनं प्रारम्भं भवति तदा एवं प्रकारेण तत्र गायति स्म। केयूरान् विभूषयन्ति पुरुषं हारा न चन्द्रोज्ज्वला न स्नानं न विलेपनं न कुसुमं नालङ्कृता मूर्धजा वान्येका समलं करोति पुरुषं या संस्कृता धार्यते सीयन्ते खलु भूषणानि सततं वाग्भूषणं भूषणम्। प्रातःकाले एव सुन्दरं भवति, तत्र तत्पश्चात् संस्कृतस्य पाठनं भवति। एवं प्रकारेण मुकुन्दमाधव शर्मा महोदय अपि तत्र रेडियो यन्त्रमाध्यमेन संस्कृतस्य पाठनं कृतासीत्। छन्द विषये यदि शिक्षणं यदि प्रारम्भं करोति तदा ज्योति विषये अपि ध्यानं दातव्यं। ज्योति इत्युक्ते ज्योति किं भवति? ज्योति जिह्वस्य विश्रामस्थानं। किमपि कथने यत्र अस्माकं जिह्वा विश्रामस्य आवश्यकता इति अनुभवति तत्रैव ज्योतिः भवति। नो चेत् किं भवति? तत्र अर्थ अनर्थ भवति। यत्र कुत्रापि यदि स्थगयति तर्हि अर्थ भवति अनर्थ। अस्माकम् असमीयायां किम् अस्ति? तत्र श्वशुरस्य गृहे जामाता गच्छति, श्वशुरः वदति नुआय गरु गाड़ी दाहिला। तत्र कथनं केन प्रकारेण करणीयम् आसीत्? जोआय गरु गाड़ी दाहिला, किन्तु कुत्र तत्र स्थातव्यं, कुत्र ज्योतिः अस्ति तद् न जानाति। एवं प्रकारेण बहु किमपि रुचिकरः वाक्यः अस्माकं भाषायाम् अस्ति। तत्र कालिदास विषये अपि वयं
शृणुम तत्र वैद्यं भवति चतुष्पादं चतुष्पादयुक्तं रसयुक्तं भवति एवं प्रकारेण तत्र एकस्मिन् सभायां तान् प्रति उक्तमासीत् भवान् एकं पद्यं वदतु तत्र श्लोकम् एकं वदतु श्लोक पद्यं चतुष्पदी तत्र रसयुक्तमपि भवेत् एवं प्रकारेण तदा कालिदास अतीव बुद्धिमत्वरेण बुद्धियुक्तेन एवम् उक्तमासीत् विराल दुग्धं पिबति विराल दुग्धं पिबति तत्र दुग्धं तत्र रसः अस्ति विराल इत्युक्ते पादचतुष्टयमस्ति एवं प्रकारेण बहु रुचिकरं किमपि वाक्यं श्रोतुं वयं शक्नुमः छन्दः विषयं मामपि तत्र रुचते छन्दः अतीव रुचिकरः भवति किन्तु प्रथमतया छन्दसः यदि शिक्षणं प्रारम्भं करोति तर्हि उत्तरतया केन प्रकारेण तत्र गीतगानं भवति जितेन्द्रमहोदयेन उक्तमासीत् यदि प्रथमतः आर्यासन्दस्य पाठं भवति कठिनं भवति अस्माकं गौतम महोदय कृपया माइक ऑफ करोतु। गौतम महोदय गौतम महोदयस्य माइक ऑफ करोतु। संशयिता भगिनी भवती करोतु एकवारं म्यूट् भवती कर्तुं शक्नोति। अतीव रुचिकरः विषयः भवति एकलव्य परिसरे बहु किमपि तत्र शिक्षणं भवति इति अहं जानामि बहु जनानां सह प्रायशः वार्तालापो भवति अस्माकं गुवाहाट्यामपि बहु किमपि चलति इदानीं संस्कृतसप्ताहस्य विषये षोडशदिन आरभ्य तत्र 22 दिनाङ्कपर्यन्तं संस्कृतसप्ताहः भविष्यति वयं सर्वे संस्कृत अनुरागी संस्कृतजीवी सर्वे मिलित्वा संस्कृतस्य माध्यमेन संस्कृतस्य उन्नतिं कृत्वा स्वकीय उन्नतौ यत् किमपि कर्तुं शक्यते तदेव अस्माकं कृते सौभाग्यस्य विषयः भवति। एकलव्य परिसरे बहु किमपि कार्यं तत्र प्रचलति इति श्रुत्वा आनन्दम् अनुभवामि। अग्रे अपि भवतु अग्रे अपि यदि सौविध्यं भवति अहं वयमपि तत्र मध्ये मध्ये भागग्रहणं करोमि कारणमस्ति इदानीं तु महाविद्यालयस्य अध्यक्षः अस्मि समय नास्ति समय तु दिवारात्रौ कार्यमेव भवति तत्र ऑनलाइन माध्यमेन केवलं डाटा प्रेषणं भवति तथापि गौतम महोदयेन निवेदनं कृतं यत् अद्य अष्टवादने अस्माकं छन्दशिक्षणस्य समापनं भविष्यति भवान् तत्र आगच्छतु ऑनलाइन माध्यमेन अहमपि तत्र आनन्दम् अनुभवामि सर्वेषां सह परिचयं जातं सर्वेषां कुशलं कामये पुनरपि एकवारं संस्कृत मातु सेवायाम् आत्मनियोगं करिष्यामः इति सम्प्रार्थ्य संस्कृत सप्ताहस्य शुभकामनां व्याहृत्य अहम् अत्रैव विरमामि। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामया सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ओम शान्ति शान्ति शान्ति। धन्यवाद मनीष शर्मा महोदयः। अधुना अग्रे संस्कृत भारती दक्षिणासाम प्रान्तस्य उपाध्यक्ष महोदयः तथैव केन्द्रीय संस्कृत विश्वविद्यालयस्य एकलव्य परिसरस्य निर्देशकः प्रोफेसर प्रभात कुमार महापात्र वर्याम् अहं प्रार्थयामि अस्माकं कृते अध्यक्ष भाषणमाध्यमेन मार्गदर्शनं करोतु इति। नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां
जगन्नाथाय ते नमः। श्रूयते वा? आं महोदय श्रूयते। अस्मिन् कार्यक्रमे दक्षिणासाम प्रान्तस्य मन्त्री गौतम चक्रवर्ती महोदयः अतिथिरूपेण विराजमानः सन्ति। मणि शर्मा महोदयः संस्कृतभारत्याः सर्वे कार्यकर्तारः दक्षिण आसाम प्रान्तस्य भवतु अथवा त्रिपुरा विभागस्य भवतु, अहमपि दायित्वमस्ति मम दक्षिण आसाम प्रान्तस्य उपाध्यक्ष दायित्वमस्ति, परन्तु अहमेव कार्यकर्ता अस्मि। बहु अस्ति जानाति। तस्य महोदयस्य उद्देश्यम् आसीत् तत्र त्रिपुरा राज्ये अथवा साक्षात् भवतु, ऑफलाइन भवतु वा ऑनलाइन मध्ये भवतु, संस्कृत भाषा केवल भाषा न तो संस्कृतम एवं संस्कृति उभयोः प्रसार भवतु इति तस्य महोदयस्य उद्देश्यम् अस्ति। केवलं तस्य महोदयस्य उद्देश्यं नास्ति, तत्र एकलव्य परिसरे ये संस्कृत विद्वांसः सन्ति समेषाम् एवं च त्रिपुरा राज्ये अपि ये संस्कृतज्ञाः सन्ति समेषाम् उद्देश्यम् अस्ति तत्र संस्कृत भाषायाः प्रचार प्रसार भवतु। सर्वेस्मिन् गृहे गेहे गेहे संस्कृतम् इति तत्र लिखितम् अस्ति। समेषां गृहे अपि संस्कृतस्य प्रचारः, अर्थात् गृहे गृहे संस्कृतं प्रचारयामः। तर्हि एका परिकल्पना अस्ति तत्र छन्दशास्त्रस्य प्रशिक्षणम्। एतेषाम् अपूर्व महोदयस्य मंजू महोदय अपि अस्ति, एवं अस्माकं वेदांत विभागस्य अध्यक्षा श्रीकर महोदय अपि अस्ति। तैः सह जितेन्द्र महोदय अपि अस्ति। मिलित्वा तत्र ते चिन्तितवन्तः कि तत्र छन्दशास्त्रस्य वर्ग कुर्मः इति। तर्हि अहं जानामि, अहमपि आदौ साहित्य विषयस्य छात्र आसम्, तदनन्तरं ज्योतिषशास्त्रस्य स्मरणे आगच्छति वसंत तिलकात् तपजा जगौग। जितेन्द्र महोदय तत्र सम्यक् अस्ति वा न? भवन्तः जानन्ति? आम् आचार्य, आं सम्यक् अस्ति। वसंत तिलकात् तपजा जगौग। आम्, उक्ता वसंत तिलकात् भजा। आम् आम्, लघुगुरु विचारः अस्ति। आम्, श्रुतबोध मध्ये अहं पठितवान्। तत्र अपि छन्दमञ्जरी अपि अहं पठितवान्। तत्र अहं दृष्टवान् तत्र पिङ्गळाचार्य प्रायः छन्दशास्त्रस्य प्रवर्तकाः पिङ्गळाचार्य अस्ति नाम जितेन्द्र महोदय। पिङ्गळः इति लिखितमस्ति। तर्हि यं किमपि भवतु तत्र छन्द विना अग्रे न गच्छामः। तर्हि छन्द पश्यतु, समग्र नॉर्थ ईस्ट मध्ये, उत्तर पूर्व भारत मध्ये पश्यन्तु, कलाशास्त्रस्य अधिकाधिक प्रभावः अस्ति। कला विना किमपि न भवति। तत्र त्रिपुरा राज्ये भवतु वा समग्र उत्तरपूर्व क्षेत्रे, उत्तरपूर्व राज्येषु भवतु। तर्हि यदि
कला तत्र छन्दशास्त्रस्य विना तत्र कला अग्रे न गच्छति। यदि स्वस्वरं गायाम छन्दभङ्ग न भवतु इति चिन्तयामः तर्हि छन्दशास्त्रस्य अपेक्षा अस्ति। एते तु साहित्यिकाः सन्ति, जितेन्द्र महोदय अपि एवं मंजू महोदय अपि अस्ति, अपूर्वपि जानाति। तत्र छन्दशास्त्रस्य प्रयोगः यदि न जानीमः तर्हि कथं तत्र शास्त्रे प्रवेशः कथं केन प्रकारेण भविष्यति। तर्हि छन्दशास्त्रस्य अपेक्षा अस्ति। तस्मात् कारणात् एते चिन्तितवन्तः तत्र छन्दशास्त्रस्य वर्गः भवति। और सफलतया ते सर्वे मिलित्वा कार्यक्रमः सफलतया कृतवन्तः सर्वे। एवं मम मनसि आगच्छति तत्र केवलं छन्दशास्त्रस्य न, सर्वेषां शास्त्राणां तत्र केन प्रकारेण कदाचित् मध्ये एते मनीष शर्मा महोदय अपि उक्तवन्तः तत्र सर्वेषां शास्त्राणां प्रयोगः कुर्मः, वर्गमाध्यमेन तत्र प्रचालयामः। एकलव्यपरिसरे केवलम् एकलव्यपरिसरस्य दायित्वं नास्ति, समग्र राज्यस्य दायित्वम् अस्ति, समग्र विभागस्य दायित्वम् अस्ति, समग्र प्रान्तस्य दायित्वम् अस्ति। तर्हि अहमपि मम पक्षतः, परिसरपक्षतः न केवलं मम पक्षतः अपि सहयोगम् अस्ति, सहयोगं करोमि। सर्वे छात्राः अपि सन्ति, अस्मदीय परिसरस्य अपि छात्राः सन्ति, बहिस्थाः अपि छात्राः सन्ति, तेपि उपकृताः भविष्यन्ति। मम आशयः अस्ति, अहं चिन्तयामि तु वर्षद्वयम् अत्रैव तिष्ठामि इति। यदि वर्षद्वयं तिष्ठामि चेत् तर्हि भवद्भिः सह मिलित्वा समग्र राज्ये, केवलं न तु समग्र राज्ये परन्तु समग्र नॉर्थ ईस्ट मध्ये उत्तरपूर्वभारत राज्येषु तत्र गत्वा सर्वत्रैव संस्कृतस्य प्रचार प्रसार कुर्मः। संस्कृतस्य प्रचार प्रसार भवति चेत् संस्कृतिं सर्वे ज्ञास्यन्ति इति मन्यते। तत्र चिन्तयन्तु, भारतस्य प्रतिष्ठा द्वे, संस्कृतं संस्कृतिस्तथा। भारतस्य द्वे प्रतिष्ठा, तत्र एकमस्ति संस्कृतं, अस्ति संस्कृति। संस्कृतं विना संस्कृतेः स्थितिः नास्ति। संस्कृतं तत्र अस्ति तत्र संस्कृतिः अपि अस्ति। अस्माकं संस्कृतम् आधारीभूतं भवति, आधारभूतं भवति संस्कृतम्। आधार संस्कृतम्, उपरि अस्ति संस्कृतिः। संस्कृतिसम्पन्ना भवामः चेत् तर्हि भारतस्य अस्माकं प्रधानमन्त्रिणः चिन्तयन्ति तत्र भारतवर्षं तत्र सर्वेषु विश्वे मुख्यस्थानम् अग्रे स्थापयिष्यति। तत्र कारणं केवलं तत्र अस्माकं संस्कृतिः एवं च संस्कृतेः अधोभागे तत्र अस्ति संस्कृतभाषा। संस्कृतभाषायाः उन्नतिः भवति चेत् संस्कृतिः अग्रे गच्छति। एवं अस्माकं संस्कृतिः यदि समग्र विश्वे संस्कृतेः प्रचार प्रसार भविष्यति तर्हि निश्चितरूपेण अस्माकं गौरवम् इति, भारतवर्षस्य गौरवम् इति तत्र सर्वाग्रे विश्वगुरु अपि भवितुम् अर्हति भारतवर्षः। तर्हि मम चिन्तनमस्ति, मम आशयः अस्ति, सर्वे मिलित्वा यत्र कुत्रापि अस्माकं परिवेशे यत्र कुत्रापि वयं तिष्ठामः तत्रैव संस्कृतस्य प्रचार प्रसार शक्यमानुसारं कुर्मः इति मम निवेदनं। सर्वे मिलित्वा समेषाम् आग्रहः अस्ति चेत् मिलित्वा तत्र समग्र राज्ये, समग्र नॉर्थ ईस्ट मध्ये संस्कृतस्य प्रचार प्रसार कुर्मः। संस्कृतसप्ताहे तत्र प्रचार प्रसार न भविष्यति, सप्ताहमाध्यमेन तत्र न भवितुमर्हति।
केवलं यदि प्रयासः कुर्मः आवर्षम् आरम्भत अन्तिमं यावत् तदा तदा वयं चिन्तयामः तत्रापि सर्वत्रैव गत्वा संस्कृतस्य प्रचार प्रसारं कुर्मः। एते ये सर्वे उद्योक्ताः सन्ति, अपूर्व शर्मा, ये तपनशील महोदय, विक्रम अपि अस्ति, अन्य मंजू महोदय अपि अस्ति, श्रीकर महोदय अपि अस्ति, सर्वे जे सन्ति मम आशीर्वादः अस्ति सर्वेषाम् उपरि। तत्र निश्चितरूपेण अग्रे एवं एकं दिनम् आगमिष्यति, तत्रापि समग्र राज्ये समग्र नॉर्थ ईस्ट मध्ये संस्कृतस्य प्रचार प्रसार एवं प्रकारेण अग्रे गच्छति। तत्र समग्र भारतवर्षे अपि लोके जनाः तत्र चकिताः भविष्यन्ति इति मम आशयः, मम चिन्तनम्। अहं ज्योतिषशास्त्रस्य अध्येतारः अस्मि, तर्हि ज्योतिषदृष्ट्या अपि अहं चिन्तयामि तत्र निश्चितरूपेण संस्कृतस्य उत्तरोत्तर उन्नति नॉर्थ ईस्ट मध्ये भविष्यति इति उक्त्वा विरम्यते। जयतु संस्कृतं, जयतु भारतम्। अस्माकं कृते अध्यक्षभाषणेन स्व आशीर्वचोभिः अस्माकं मार्गदर्शनं कृतम् अस्ति। अतः महोदयस्य कृते पुनः पुनः धन्यवादः। अधुना धन्यवाद ज्ञापनाय अहं प्रिया भगिनीम् कारयामि। वर्णानामर्थसङ्घानां रसानां छन्दसामपि मङ्गलानां च कर्तारौ वन्दे वाणिविनायकौ। देव नमो नमः। संस्कृतसप्ताहस्य शुभकामनाश्च। महतः हर्षस्य विषयः अयं यत् संस्कृतभारती दक्षिण असम प्रान्तेन आगस्ट् मासस्य 10-दिनाङ्कतः 16-दिनाङ्कपर्यन्तम् शिक्षणकार्यक्रमः आयोजितः। इतः पूर्वं मन्त्रोच्चारणकार्यक्रमः अपि अभवत्। संस्कृतभारती दक्षिण असमप्रान्तद्वारा नैकः कार्यक्रमः अपि भवति। सम्प्रति अहं चन्दशिक्षणवर्गस्य समापनसमारोहे धन्यवादज्ञापनाय उपस्थितः अस्मि। सर्वप्रथमहम् अस्य चन्दशिक्षणवर्गस्य शिक्षकः डॉक्टर जितेन्द्र तिवारी महोदयं पक्षतः धन्यवादं ज्ञापयामि। महोदयः एकसप्ताहव्यापी अस्मान् सरलतया छन्दविषये ज्ञानप्रदानं कृतवन्तः। तदर्थं महोदयमहं प्रणतिपुरस्सरं धन्यवादं ज्ञापयामि। तथा च अस्य कार्यक्रमस्य मुख्य अतिथिरूपेण डॉक्टर मणिशर्मा महोदयः आसन्। तेषामपि अहं प्रणतिपुरस्सरं धन्यवादं ज्ञापयामि। अस्य कार्यक्रमस्य अध्यक्षरूपेण अस्माकं केन्द्रीयसंस्कृतविश्वविद्यालयस्य एकलव्यपरिसरस्य निर्देशकमहोदयः प्रोफेसर् प्रभात्कुमार महापात्रमहोदयम् अहं प्रणतिपुरस्सरं धन्यवादं ज्ञापयामि। डॉक्टर मंजुषा महोदया, विक्रम महोदयः, शर्मा महोदयः, शेखर महोदयः, मोहनलाल महोदयः, ये मङ्गलाचरणं कृतवन्तः, मन्त्रम् उक्तवन्तः, गीतं श्लोकगानं कृतवन्तः, तेषां सर्वेषाम् अहम् एकतन्त्रेण धन्यवादं ज्ञापयामि। अस्य कार्यक्रमस्य सुष्ठुरूपेण सञ्चालनं कृतवती पूर्णिमा देवनाथ भगिनीमपि अहं धन्यवादं ज्ञाप्य विरमामि विस्तरामि। धन्यवाद भगिनी। अधुना वयं सर्वे कार्यक्रमस्य अन्तिमचरणे स्मः। अतः शान्तिमन्त्रेण कार्यक्रमस्य समापनं कुर्मः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामया, सर्वे भद्राणि पश्यन्तु,
मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांतिः। नमो नमः। धन्यवादः। नमो नमः। शुभ रात्रि। पुनर्मिलामः। शुभरात्रिः शुभरात्रिः। नमस्कार शुभरात्रि महोदय, पुनः मिलामः। शिवरात्रि विशेषतः जितेन्द्र महोदयस्य कृते धन्यवाद वचांसि। अपूर्व तिष्ठामि। जी महोदय, धन्यवादः। नमस्कार। मणिशर्मा महोदय, धन्यवादः।